शिवरक्षास्तोत्रं विनियोगः ॐ अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्यऋषिः श्रीसदाशिवो देवता अनुष्टुप् छन्दः श्रीसदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे विनियोगः चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठे नरः गंगाधरः शिरः पातु भालमर्देन्दुशेखरः नयने मदन्ध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारार्ती मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां क्षितिकन्धरः श्रीकण्ठः पातु मे कण्ठः स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणा सिंधु सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठे स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्या त्रैलोके विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणा अभयंकरनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगिन्द्रो याज्ञवल्क्य तथा लिखत्।